बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। ओम श्री राधा कृष्णाभ्याम नमः। हरि ओम तत्सत। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणम द्वितीयः स्कन्धः अथ प्रथमो अध्यायः। ओम नमो भगवते वासुदेवाय। श्री सुक उवाच। बरीयानिस्ते प्रश्नः कृतो लोकहितं नृप। आत्मवित्सम्मतः पुंसां श्रोतव्यादिषु यः परः। श्रोतव्यादीनि राजेन्द्र नृणां सन्ति सहस्रशः। अपश्यतामात्मतत्त्वं ग्रहेषु ग्रहमेधिनां। निद्रया ह्रियते नक्तं व्यवायेन च वावयः। दिवाचार्थे हया राजन् कुटुम्बभरणेन वा। देहापत्यकलत्रादिषु आत्मसैन्येष्वसत्स्यपि तेषां प्रमत्तो निधनं पश्यन्नपि न पश्यति। तस्माद् भारत सर्वात्मा भगवानीश्वरो हरिः। श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्चेच्छता भयम्। एतावान् सांख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसाम् अन्ते नारायण स्मृतिः। प्रायेण मुनयो राजन् निवृत्ता विदिशेधतः। नैर्गुण्यस्था रमन्ते स्म गुणानुकथने हरेः। इदं भागवतं नाम पुराणं ब्रह्मसंहितं। अधीतवान् द्वापरादौ पितुर्द्वैपायनादहम्। परिनिष्ठितोऽपि नैर्गुण्ये उत्तम श्लोकलीलया। गृहीतचेता राजर्षे आख्यानं यदधीतवान्। तदहं ते विधास्यामि महापौरुषिको भवान्। यस्य श्रद्धतामाशु स्यान्मुकुन्दे मतिः सती। एतन्निर्विद्यमानानाम् इच्छतां कुतो भयं। योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनं। किं प्रमत्तस्य बहुभिः परोक्षैर्हायनैरिह। वरं मुहूर्तं विदितं घटेत श्रेयसे यतः। खट्वाङ्गो नाम राजर्षिर्ज्ञात्वेयत्तामिहायुषः। मुहूर्तात् सर्वमुत्सृज्य गतवान् भयं हरिं। तवाप्येतर्हि कौरव्ये सप्ताहं जीवितावधिः। उपकल्पय तत्सर्वं तावद्यत् साम्प्रदायिकम्। अन्त्यकाले तु पुरुष आगते गतसाध्वसः। छिन्द्याद् शङ्गशस्त्रेण स्पृहां देहे नुये च तं। गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः। शुचौ विविक्त आसीनो विधिवत् कल्पितासने। अभ्यसेन्मनसा शुद्धं तीव्रद्ब्रह्माक्षरं परं।
मनो यच्छेज्जित् श्वासो ब्रह्मबीजं विस्मरन् नियच्छेद् विषयेभ्योक्षान् मनसा बुद्धिसारथिः मनः कर्मभिराक्षिप्तं शुभार्थे धारयेद् धिया तत्रैकावयवं ध्यायेद् व्युच्छिन्नेन चेतसा मनो निर्विषयं युक्त्वा ततः किञ्चिन्न स्मरेत् पदं तत्परमं विष्णोर्मनो यत्र प्रसीदति रजस्तमोभ्यामाक्षिप्तं विमूढं मन आत्मनः यच्छेद्धारणया धीरो हन्ति या तत्कृतं मलं यस्यां सन्धार्यमाणायां योगिनो भक्तिलक्षणः आशु सम्पद्यते योग आश्रयं भद्रमीक्षितः। राजोवाच यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरेदाशु पुरुषस्य मनोमलं। श्री शुक उवाच जितासनो जितश्वासो जितसंगो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धारयेद् धिया विशेषस्तस्य देहोऽयं स्थविष्ठश्च स्थवीयसां यत्रेदं दृश्यते विश्वं भूतं भव्यं भवच्च श्रुतसत् आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराजः पुरुषो योऽसौ भगवान् धारणाश्रयः पठन्ति पाषाणैर्प्रपदे रसातलं पातालमेतस्य हि पादमूलं पठन्ति पाषाणैर्प्रपदे रसातलं महातलं विश्वसृजोऽथ गुल्फौ तलातलं वै पुरुषस्य जङ्घे द्विजानुनि सुतलं विश्वमूर्ते रुरुद्वयं वितलं चातलं च महीतलं तज्जघनं महीपते नभस्थलं नाभिसरो गृह्णन्ति उरः स्थलं ज्योतिर्निकुमस्य ग्रीवामहर्वदनं वै जनोस्य तपोरराटिं विदुरादिपुंसः सत्यं तु शीर्षाणि सहस्रशीर्षा इन्द्रादयो बाहव आहुरुस्त्राः कर्णोदिसहस्रोत्रममुष्य शब्दः नासत्यदश्रौ परमस्य नासे घ्राणोस्य गन्धो मुखमग्निरिद्धः द्योरक्षिणी चक्षुर्भूतपतङ्गः पक्ष्माणि विष्णोरहनियुभे च तद्भ्रुविजृम्भः परमेष्ठिधिष्ठे मापोष्य तालुरस एव जिह्वा छन्दांस्यनन्तस्य शिरो गृह्णन्ति द्रष्टा यमः स्नेहकलाद्विजानि ह्याशो जनोन्मादकरी च माया दुरन्तसर्गो यदपाङ्गुमुक्षः व्रीडोत्तरोष्ठोधर एव लोभो धर्मः स्तनो धर्मपथोस्य पृष्ठं कस्तस्य मेढ्रं वृषणौ च मित्रौ कुक्षिः समुद्रा गिरयोस्थि सङ्घाः नद्योस्य नाड्योऽथ तनुरुहाणि महीरुहा विश्वतनुर्नृपेन्द्र अनन्तवीर्यः स्वसितं मातरिश्वा गतिर्वयः कर्मगुणप्रवाहः ईशस्य केशान् विदुरम्बुवाहान् वासस्तु सन्ध्यां कुरुवर्य भूम्नः अव्यक्तमाहुर्हृदयं मनश्च सचन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिं महिमा मनन्ति सर्वात्मनोऽन्तः
कर्णं गिरित्रम् अश्वाश्वतर्युष्टगजा नखानि सर्वे मृगाः पशवः श्रोणीदेशे वयांसि तद्व्याकरणं विचित्रं मनुर्मनीषा मनुजो निवासः गन्धर्वविद्याधरचारणाप्सरः स्वरस्मृतिर्सुरानीकवीर्यः ब्रह्माननं छत्रभुजो महात्मा विडूरुरङ्घ्रिसृत कृष्णवर्णः नानाविधाभिजिगणोपपन्नो द्रव्यात्मकः कर्मवितान् योगः इयान् सा विश्वविग्रहस्य यः सन्निवेशः कथितो मया ते सन्धार्यतेऽस्मिन् वपुषि स्थविष्ठे मनः स्वबुद्ध्या न यतोऽस्ति किञ्चित् सा सर्वधीवृत्यनुभूत सर्व आत्मा यथा स्वप्नजनैक्षितैकः तं सत्यमानन्दनिधिं भजेत नान्यत्र सज्जेद यत आत्मपातः। इति श्रीमद्भागवते पुराणे महापुराणे पारमहंस्यां संहितायां द्वितीये स्कन्धे महापुरुष संस्थानुवर्णने प्रथमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ द्वितीयो अध्यायः। श्रीशुक उवाच एवं पुराधारण्यात्मयोनिर्नष्टां स्मृतिं प्रत्यवरुध्य तुष्टात् तथा ससर्जेदं मोघदृष्टिर्यथाप्ययात् प्राग् व्यवसाय बुद्धि शाब्दस्य हि ब्रह्मण एष पन्था यन्नामभिर्ध्यायति धीरपार्थैः परिभ्रमस्तत्र न विन्दतेऽर्थान् मायामये वासनयाशयानः अतः कविर्नामसु यावदर्थः स्याद् प्रमत्तो व्यवसाय बुद्धिः सिद्धेन्यथार्थे नयतेत तत्र परिश्रमं तत्र समीक्षमाणः सत्यां चितौ किं कशिपोः प्रयासैर्बाहौ स्वसिद्धे ह्युपवर्हणैः किं सत्यञ्जलौ किं पुरुधान्नपात्र्या दिग्वल्कलादौ सति किं दुकूलैः चीराणि किं पथि न सन्ति दिशन्ति भिक्षां नैवाङ्घ्रिपाः परभृतः सरितोऽप्यशुष्यन् रुद्धा गुहाः किं जितोवतिनोपसन्नान् कस्माद् भजन्ति कवयो धनदुर्मदान्धान् एवं स्वचित्ते स्वत एव सिद्ध आत्मा प्रियोऽर्थो भगवान् अनन्तः तं निर्वृत्तो नियतार्थो भजेत संसार हेतु परमश्च यत्र कस्तां त्वनादृत्य परानुचिन्तां ऋते पशून् सतीं नाम युञ्ज्यात् पश्यञ्जनं पतितं वैतरण्या स्वकर्मजान् परितापाञ्जुषाणाम्। इस श्लोक को फिर से पढ़ देते हैं एक बार। कस्तां त्वनादृत्य परानुचिन्ता मृते पशून् सतीं नाम युञ्ज्यात् पश्यञ्जनं पतितं वैतरण्यां स्वकर्मजान् परितापाञ्जुषाणं केचित् स्वदेहान्तरहृदयावकाशे प्रादेशमात्रं पुरुषं वसन्तं चतुर्भुजं कञ्जरथाङ्गशङ्ख गदाधरं धारणया स्मरन्ति प्रसन्नवक्त्रं नलिनायतेक्षणं कदम्बकिञ्जल्कपिसङ्गवाससं लसन्महारत्नहिरण्यमयाङ्गदं स्फुरन्महारत्नकिरीटकुण्डलम् उन्निद्रहत्पङ्कजकर्णिकालये योगेश्वरास्थापितपादपल्लवं श्रीलक्ष्मणं कौस्तुभरत्नकन्धरम् अम्लानलक्ष्म्या वनमालयार्चितम्
विभूषितं मेखलयाङ्गुलीयकैर्महाधनैर्नूपुरकङ्कणादिभिः स्निग्धामलाकुञ्चितनीलकुन्तलैर्विरोचमानान् नहासपेशलम् अदीनलीलाः सितेक्षणोल्लसद् भ्रूभङ्गसंसूचितभूर्यनुग्रहम् ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत् तस्माद् भ्रुवोरन्तर्मुन्नयेत् निरुद्धसप्तायतनोऽनपेक्षः स्थित्वा मुहूर्तार्धं कुण्ठदृष्टिर्निर्भिद्ये मूर्धन् विसृजेत् परं गतः यदि प्रयास्यन् नृपपारमेष्ठ्यं वैहायसानामुत यद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सहैव गच्छेन मनसेन्द्रियैश्च योगेश्वराणां गतिमाहुरन्तर्बहिस्त्रिलोक्याः पवनान्तरात्मनां न कर्मभिस्तां गतिमाप्नुवन्ति विद्या तपो योगसमाधिभाजां वैश्वानरं याति विहाय सा गतः सुषुम्णया ब्रह्मपथेन शोचिषा विधूतकल्कोऽथ हरेरुदस्तात् प्रयाति चक्रं नृपशैशुमारं तद्विश्वनाभिं त्वतिवर्त्य तद्विश्वनाभिं त्वतिवर्त्य विष्णोरणीयसा विरजेनात्मनैकः नमस्कृतं ब्रह्मविदामुपैति कल्पायुषो यद्विबुधा रमन्ते अथो अनन्तस्य मुखानलेन दन्दह्यमानं सन्निरीक्ष्य विश्वं निर्याति सिद्धेश्वरजुष्टिधिष्णयं यद्द्वैपरार्ध्यं तदुपारमेष्ठयं न यत्र शोको न जरा न मृत्युर्नार्तिर्न चोद्वेग ऋते कुतश्चित् यच्चित्ततोदः कृपया निदं विदां दुरन्तदुःखप्रभवानुदर्शनात् ततो विशेषं प्रतिपद्य निर्भयः तेनात्मनापोन्नलमूर्तिरत्वरन् ज्योतिर्मयो वायुमुपेत्य काले वायव्यात्मनाखं बृहदात्मलिङ्गं घ्राणेन गन्धं रसनेन वैरसं रूपं तु दृष्ट्या श्वसनं त्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाकुतिमुपैति योगी सभूतसूक्ष्मेन्द्रियसन्निकर्षं मनोमयं देवमयं विकार्यम् संसाद्य गत्या सहतेन याति विज्ञानतत्त्वं गुणसन्निरोधं तेनात्मनात्मानमुपैति शान्तम् आनन्दमानन्दमयोऽवसाने एतां गतिं भागवतीं गतो यः स वै पुनर्नेह विसञ्जतिङ् एते श्रुतिते नृपवेदगीते त्वयाभिप्रष्टे सनातने च ये वै पुरा ब्रह्मण आह पृष्ठ आराधितो भगवान् वासुदेवः न यतोऽन्यः शिवः पन्था विशतः संसृता विह वासुदेवे भगवति भक्तियोगो यतो भवेत् भगवान् ब्रह्मकार्त्स्येन त्रिरन्वीक्ष्य मनीषया तदध्यवस्यत् कूटस्थो रतिरात्मन् यतो भवेत् भगवान् सर्वभूतेषु लक्षितः स्वात्मना हरिः दृश्यैर्बोधध्यादिभिर्द्रष्टालक्षणैरनुमापकैः तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणां
पिबन्ति ये भगवत आत्मनः सतां कथामृतं श्रवणपुटेषु संवृतं पुनन्ति ते विषयविदूषिताशयं व्रजन्ति तच्चरणसरोरुहान्तिकम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीय स्कन्धे पुरुष संस्था वर्णनम नाम द्वितीयोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ तृतीयोऽध्यायः। श्री शुक उवाच एवमेतन्निगदितं पृष्टवान् यद्भवान् मम नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणां ब्रह्मवर्चसकामस्तु यजेत ब्रह्मणस्पतिम् इन्द्रिमिन्द्रियकामस्तु प्रजाकामः प्रजापतीन् देवीं मायां तु श्रीकामस्तेजस्कामो विभावसुं वसुकामो वसून् रुद्रान् वीर्यकामोऽथ वीर्यवान् अन्नाद्यकामस्त्वदितिं स्वर्गकामोदितेः सुतान् विश्वान् देवान् राज्यकामः सान्ध्यान् संसाधको विशाम् आयुष्कामोऽश्विनौ देवौ पुष्टिकाम् इलां यजेत् प्रतिष्ठाकामः पुरुषो रोदसी लोकमातरौ रूपाभिकामो गन्धर्वान् स्त्रीकामोऽप्सर उर्वशीम् आधिपत्यकामः सर्वेषां यजेत परमेष्ठिनम् यज्ञं यजेत यशस्कामः कोशकामः प्रचेतसं विद्याकामस्तु गिरिशं दाम्पत्यार्थ उमां सतीं धर्मार्थ उत्तम श्लोकं तन्तुं तन्वन् पितरन् यजेत रक्षाकामः पुण्यजनान् नोजस्कामो मरुद्गणान् राज्यकामो मनून् देवान् निरतिं त्वभिचरन् यजेत कामकामो यजेत सोमं कामः पुरुषं परम् कामः सर्वकामो वा मोक्षकाम उदारधीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् एतावानेव यजतामिह निःश्रेयसोदयः भगवत्यचलो भावो यद्भागवत संगतः ज्ञानं यदा प्रतिनिवृत्तगुणोर्मिचक्रमात्मप्रसाद उत यत्र गुणेष्वसङ्गः कैवल्यसम्मतपथस्त्वथ भक्तियोगः को निर्वृत्तो हरिकथासुरतिं न कुर्यात्। शौनक उवाच इत्यभिव्याहृतं राजा निशम्य भरतर्षभः किमन्यत् पृष्टवान् भूयो वैयासिकी मृषिं कविम् एतच्छुश्रूषतां विद्वन् सूतनो अर्हसि भाषितुं कथा हरिकथोदरकाः शतां स्युः सदसि ध्रुवं स वै भागवतो राजा पाण्डवेयो महारथः बालक्रीडनकैः क्रीडन् कृष्णक्रीडां या आददे वैयासिकिश्च भगवान् वासुदेवपरायणः उरुगाय गुणोदाराः सतां स्युर्हि समागमे आयुर्हरति वै पुंसाम् उद्यन्नस्तं च यन्नसौ तस्यर्थे यच्छ्रणो नीत उत्तम श्लोकवार्तया तरवः किं न जीवन्ति भस्त्राः किं न श्वसन्त्युत न खादन्ति न मेहन्ति किं ग्राम पशवो परे स्वविड्बराहोष्ट्रखरैः संस्तुतः पुरुषः पशुः न यत्कर्णपथोपेतो जातु नाम गदाग्रजः बिलेवतो
विक्रम विक्रमान्ये न शृण्वतः कर्णपुटे नरस्य जिह्वा सती दार्दुरिकेव सूत न चोपगायति युर्गाय गाथाः भारः परं पट्टकिरीटजोष्टम् अपि उत्तमाङ्गं ननमेन्मुकुन्दं सावौ करौ नो कुरुतः सपर्यां हरेर्लसत् काञ्चन कङ्कणौ वा बर्हायिते ते नयने नराणां लिङ्गानि विष्णोर्न निरीक्षतो ये पादौ नृणां तौ द्रुमजन्म भाजौ क्षेत्राणि नानुव्रजतो हरेर्यो जीवञ्छवो भागवताङ्घ्रिरेणुं न जातु मर्त्योभिलभेत यस्तु श्रीविष्णुपद्या मनुजस्तुलस्याः स्वसञ्छवो यस्तु न वेद गन्धं तदश्मसारं हृदयं वतेदं यद् तदश्मसारं हृदयं वतेदं यद्गृह्यमाणैर्हरिनामधेयैः न विक्रियेताथ यदा विकारो नेत्रे जलं गात्ररुहेषु हर्षः अथाभिधेयङ्ग मनोनुकूलं प्रभाससे भागवत प्रधानः यदाह वैयास किरात्मविद्या विशारदो नृपतिं साधु पृष्टः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीय स्कन्धे तृतीयो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ चतुर्थोऽध्यायः। श्रुत उवाच वैयासिकैरिति वचस्तत्त्वनिश्चयमात्मनः उपधार्य मतिं कृष्णे औत्तरेयः सतीं व्यधात् आत्मजाया सुतागार पशुद्रविणबन्धुषु राज्ये चाविकले नित्यं विरूढां ममतां जहौ पप्रच्छ चेममेवार्थं यन्मां पृच्छथ सत्तमाः कृष्णानुभावश्रवणे श्रद्धानो महामनाः संस्थां विज्ञाय सन्न्यस्य कर्मत्रैवर्गिकं च यत् वासुदेवे भगवती आत्मभावं दृढं गतः। राजोवाच समीचीनं वचो ब्रह्मन् सर्वज्ञस्य तवानघ तमो विशीर्यते मह्यं हरेः कथयतः कथां भूय एव विवित्सामि भगवानात्ममायया यथेदं सृजते विश्वं दुर्विभाव्यमधीश्वरैः यथा गोपायति विभुर्यथा संयच्छते पुनः यां यां शक्तिमुपाश्रित्य पुरुषशक्तिः परः पुमान् आत्मानं क्रीडयन् क्रीडन् करोति विकरोति च नूनं भगवतो ब्रह्मन् हरेरद्भुतकर्मणः दुर्विभाव्यमिवा भाति कविश्चापि चेष्टितं यथा गुणास्तु प्रकृतेर्युगपत्क्रमशोऽपि वा बिभर्ति भूरि सत्त्वेकः कुर्वन् कर्माणि जन्मभिः विचिकित्सित मे तन्मे ब्रवीतु भगवान् यथा शाब्दे ब्रह्मणि निष्णातः परस्मिंश्च भवान् खलु। सूतवाच इत्युपामन्त्रितो राज्ञा गुणानुकथने हरेः हृषीकेशमनुस्मृत्य प्रतिवक्तुं प्रचक्रमे। श्री शुक उवाच महापरस्मै पुरुषाय भूयसे सदुद्भवस्थाननिरोधलीलया गृहीतशक्तित्रितयाय देहिनाम् अन्तर्भवायानुपलक्ष्य वर्त्मने भूयो नमः सद्व्रजनाच्छिदेस्ता असम्भवायाखिलसत्त्वमूर्तये पुंसां पुनः पारमहंस आश्रमे व्यवस्थितानामनुमृग्यदाशुषे नमो नमस्तेऽस्तु
वृषभाय सात्वतां विदुरकाष्ठाय मुहुकुयोगिनां निरस्तसाम्यातिशयेन राधसा स्वधामनि ब्रह्मणि रस्यते नमः। यत्कीर्तनं यत् स्मरणं यदीक्षणं यद्वन्दनं यच्छ्रवणं यदर्हणं लोकस्य सद्यो विधुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः। विचक्षणाय चरणोपसादनात् संगं व्युदस्यो भयतोऽन्तरात्मनः विन्दन्ति हि ब्रह्मगतिं गतक्लमाः तस्मै सुभद्रश्रवसे नमो नमः। तपस्विनो दानपराय यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विना यदर्पणं तस्मै सुभद्रश्रवसे नमो नमः। किरातहूणान्ध्रपुलिन्दपुल्कसा आविर्कङ्का यवनाः खसादयः येने च पापा यदुपाश्रयाश्रयाः शुध्यन्ति तस्मै प्रभुविष्णवे नमः। सा एष आत्मात्मवतामधीश्वर स्त्रयीमयो धर्ममयस्तपोमयः। स एष आत्मात्मवतामधीश्वरः त्रयीमयो धर्ममयस्तपोमयः गतव्यलीकैरजशङ्करादिभिः वितर्कलिङ्गो भगवान् प्रसीदतां श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकवृष्णिः सात्वतां प्रसीदतां मे भगवान् सतां पतिः। यदङ्घ्यभिध्यानसमाधिधौतया धियानुपश्यन्ति हि तत्त्वमात्मनः वदन्ति चैतत् कवयो यथा रुचं स मे मुकुन्दो भगवान् प्रसीदतां प्रचोदितायेन पुरा सरस्वती वितन्वदाजस्य सतीं स्मृतिं हृदि स्वलक्षणा प्रादुर्भूत्किलास्यतः स मे ऋषीणां रसभा प्रसीदतां भूतैर्महद्भिर्य इमाः पुरो विभुर्निर्मायशेते यदमुषु पुरुषः भुङ्क्ते गुणान् षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् वचांसि मे। नमस्तस्मै भगवते वासुदेवाय वेधसे पपुर्ज्ञानमयं सौम्या यन्मुखाम्बुरुहाशवम् एतदेवात्मभूराजन् नारदाय विपृच्छते वेदगर्भोऽभ्यधात् साक्षात् यदाह हरिरात्मनः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीये स्कन्धे चतुर्थोऽध्यायः। बोलो वृन्दावन बिहारी लाल की जय। अथ पंचमोऽध्यायः। नारद उवाच देवदेव नमस्तेस्तु भूतभावन पूर्वज तद्विजानीह यज्ज्ञानम् आत्मतत्त्वनिदर्शनं यद्रूपं यदधिष्ठानं यतः सृष्टमिदं प्रभो यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः सर्वं ह्येतद् भवान् वेद भूतभव्य भवत्प्रभुः करामलकवद विश्वं विज्ञानावसितं तौ यद्विज्ञानो यदाधारो यत्परस्त्वं यदात्मकः एकः सृजसि भूतानि भूतैरेवात्ममायया आत्मन् भावयसेतानि न पराभावयन् स्वयं आत्मशक्तिं वष्टभ्ये ऊर्णनाभिरिवाक्लमः नाहं वेद परं यस्मिन् नापरं न समं विभो नामरूपगुणैर्भाव्यं सदसत् किञ्चिदन्यतः स भवान् चरद्घोरं यत्
तपः सुसमाहितः तेन खेदैशेनस्त्वं पराशङ्कां प्रयच्छसि एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वरः विजानीहि यथैवेद एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वर विजानीहि यथैवेदम् अहं बुद्धेनुशासितः। ब्रह्मोवाच सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितम् यदहं चोदितः सौम्ये भगवद्वीर्यदर्शने नानृतं तव तच्चापि यथा मां प्रब्रवीषि भोः अविज्ञाय परं मत्त एतावत्त्वं यतो हि मे येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहं यथार्कोऽग्निर्यथा सोमो यथर्क्ष गृहतारकाः तस्मै नमो भगवते वासुदेवाय धीमहि यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुम् विलज्जमानया यस्य यथा तुमीक्षा पथे मुया विमोहिता विकथन्ते ममाहमिति दुर्धियः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च वासुदेवात् परो ब्रह्मन् न चान्योऽर्थोऽस्ति तत्त्वतः नारायण परा वेदा देवा नारायणाङ्गजाः नारायण परा लोका नारायण परा मखाः नारायण परो योगो नारायण परं तपः नारायण परं ज्ञानं नारायण परा गतिः तस्यापि द्रष्टुरीशस्य कूटस्याखिलात्मनाः तस्यापि द्रष्टुरीशस्य कूटस्थस्याखिलात्मनः सृज्यं सृजामि सृष्टोऽहं ईक्षैवाभिचोदिताः सत्त्वं रजस्तम इति निर्गुणस्य गुणास्त्रयः स्थितिसर्गनिरोधेषु गृहीता मायया विभोः कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः बध्नन्ति नित्यदा मुक्तं मायेनं पुरुषं गुणाः स एष भगवान् लिङ्गैस्त्रीभिरेभिर्धोक्षजाः स एष भगवान् लिङ्गैस्त्रीभिः एभिरधोक्षजः स्वलक्षितगतिर्ब्रह्मन् सर्वेषां मम चेश्वरः कालं कर्म स्वभावं च मायेशो मायया स्वया आत्मन् यदृच्छया प्राप्तं विभुभूषुरुपाददे कालात् गुणव्यतिकरः परिणामः स्वभावतः कर्मणो जन्म महतः पुरुषाधिष्ठिताद्भूत महतस्तु विकुर्वाणाद्रजः सत्त्वोपबृंहितात् तमः प्रधानस्त्वभवद् द्रव्यज्ञानक्रियात्मकः सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्त्रिधा वैकारिकस्तैजसश्च तामसश्चेति यद्भिदा द्रव्यशक्तिः क्रियाशक्तिर्ज्ञानशक्तिरिति प्रभो तामसादपि भूतादेविर्गुणैर्गुणा
विकुर्वाणाद् भून्नभः तस्य मात्रा गुणः शब्दो लिङ्गं यद् द्रष्टृदृश्ययोः नभसोऽथ विकुर्वाणाद् भूतिस्पर्शगुणो नीलः परान्वयाच्छब्दवांश्च प्राण ओजः सहो बलं वायोरपि विकुर्वाणात् कालकर्मस्वभावतः उत्पद्यत तेजो वै रूपवत् स्पर्शशब्दवत् तैजसस्तु विकुर्वाणात् आसीदम्भो रसात्मकं रूपवत् स्पर्शवच्चाम्भो घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणाद् अम्भसो गन्धवान् भूत् परान्वयाद् रसस्पर्श शब्दरूपगुणान्वितः वैकारिकान् मनोजज्ञे देवा वैकारिकादश दिग्वातार्कप्रचेतोष्वे वह्नीन्द्रोपेन्द्रमित्रकाः तैजसात् तु विकुर्वाणाद् इन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिर्बुद्धिः प्राणश्च तेजसौ श्रोत्रं त्वघ्राणदृग्जिह्वा वाग्दोर्मेढ्राङ्घ्रिपायवः यदैते संगता भावा भूतेन्द्रियमनोगुणाः यदा यतन्निर्माणे नशे कुर्ब्रह्मवित्तम् तदा संहत्य चान्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय चोभयं ससृजुर्यदः वर्षपूगसहस्रान्ते तदण्डमुदकेशयं कालकर्मस्वभावस्थो जीवो जीवं जीवयत् स एव पुरुषस्तस्माद्दण्डं निर्भय स एव पुरुषः तस्माद्दण्डं निर्वेद्य निर्गतः सहस्रोर्वङ्घ्रिबाह्वक्षः सहस्रानन शीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरधः सप्तोर्ध्वं जघनादिभिः पुरुषस्य मुखं ब्रह्म छत्रमेतस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रोऽभ्यजायत भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः हृदाश्वरलोक उर्षा महर्लोको महात्मनः ग्रीवायां जनलोकश्च तपोलोकः स्तनद्वयात् मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्यां चातलं क्लृप्तमूरुभ्यां वितलं विभो जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलं महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलं पातालं पादतलत् इति लोकमयः पुमान् भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्ध्ना इति वा लोककल्पना। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीये स्कन्धे पंचमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। षष्ठो अध्यायः। ब्रह्मोवाच वाचं वह्निर्मुखं क्षेत्रं छन्दसां सप्तधातवः हव्यकव्यामृतान्नानां जिह्वा सर्वरसस्य च सर्वासूनां च वायोश्च
तन्नासे परमायने अश्विनो रोषधीनां च घ्राणो मोद प्रमोदयोः रूपाणां तेजसां चक्षुर्दिवः सूर्यस्य चाक्षिणे कर्णो दिशां च तीर्थानां श्रोत्रमाकाशशब्दयोः तद्गात्रं वस्तुसाराणां सौभगस्य च भाजनं त्वगस्य स्पर्शवायोश्च सर्वमेधस्य चैव हि रोमाण्योद्भिज्य जातीनां यैर्वा यज्ञस्तु संभृतः केशश्मश्रुनखान्यस्य शिलालोहाभ्रविद्युतां बाहवो लोकपालानां प्रायशः क्षेमकर्मिणां विक्रमो भूर्भुवः स्वश्च क्षेमस्य शरणस्य च सर्वकामवरस्यापि हरेश्चरण आस्पदम् अपां वीर्यस्य सर्गस्य पर्जन्यस्य प्रजापतेः पुंसः शिष्ण उपस्थस्तु प्रजात्यानन्दनिवृत्तेः पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद। हिंसायां निरतेर्मृत्योर्निरस्यस्य गुदः स्मृतः पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद। हिंसायां निरतेर्मृत्योर्निरस्यस्य गुदः स्मृतः पराभूतेर्धर्मस्य तमश्चापि पश्चिमः नाड्यो नदनदीनां तु गोत्राणामस्ति संहतिः अव्यक्तरससिन्धूनां भूतानां निधनस्य च उदरं विदितं पुंसो हृदयं मनसः पदं धर्मस्य मम तुभ्यं च कुमाराणां भवस्य च विज्ञानस्य च सत्त्वस्य परस्यात्मा परायणम् अहं भवान् भवश्चैव तैमे मुनियोऽग्रजाः सुरासुरनरा नागाः खगा मृगसरीसृपाः गन्धर्वाप्सरसो यक्षा रक्षो भूतगणोर्गः पशवः पितराः सिद्धा विद्याध्राश्चारणाद्रुमाः अन्ये च विविधा जीवा जलस्थलनभौकसः ग्रहर्क्षकेतवस्तारास्तडितः स्तनयित्वन्नवः सर्वं पुरुष एवेदं भूतभव्यं भवच्च यत् तेनेदमावृतं विश्वं वितस्तिमधितिष्ठते स्वधिष्णयं प्रतपन् प्राणो बहिष्प्रतपत्यसौ एवं विराजं प्रतपस्तपत्यन्तर्बहिः पुमान् सोमृतस्याभयस्येषो मर्त्यमन्नं यदत्यगात् महिमैष ततो ब्रह्मन् पुरुषस्य दुरत्ययः पादेषु सर्वभूतानि पुंसः स्थितपदो विदुः अमृतं क्षेमं भयं त्रिमूर्ध्नो धायि मूर्धसु पादास्त्रयो बहिश्चासन् प्रजानां य आश्रमाः अन्तस्त्रिलोक्या सत्त्वपरो गृहमेधो बृहद्व्रतः श्रुतिविचक्रमे विश्ववङ्ग शासनानसने उभे यद्विद्या च विद्या च पुरुषस्तु भयाश्रयाः
यस्माद्दण्डं विराट्यज्ञे भूतेन्द्रियगुणात्मकः तद्द्रव्यमत्यगाद्विश्वं गोभिः सूर्य इवातपन् यदास्य नाभ्यनलिनाद् अहमासं महात्मनः नावेदं यज्ञसंभारान् पुरुषावयवाद्रते तेषु यज्ञस्य पशवः सवनस्पतयः कुशाः इदं चादेवयजनं कालश्चोरुगुणान्वितः वस्तून्योषधयः स्नेहा रसलोहमृदोज्जलं ऋचो यजूंसि सामानि चातुर्होत्रं च सत्तम नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवतानुक्रमः कल्पः संकल्पस्तन्त्रमेव च गतयो मतयः श्रद्धा प्रायश्चित्तं समर्पणं पुरुषावयवैरेते संभाराः संभृता मया इति संभृतसंभारः पुरुषावयवैरहं तमेव पुरुषं यज्ञं तेनैवायजमीश्वरं ततस्ते भ्रातर इमे प्रजानां पतयो नौ अयजन् व्यक्तमव्यक्तं पुरुषं सुसमाहिताः ततश्च मनवः काले ईजिरे ऋषयो परे पितरो विबुधा दैत्या मनुष्याः क्रतुभिर्बुभुम् नारायणे भगवती तदिदं विश्वमाहितं गृहीतमायोरुगणः सर्गादावगुणः स्वतः सृजामि तन्नियुक्तोऽहं हरो हरति तद्वशः विश्वं पुरुषरूपेण परिपाति त्रिशक्तिधृक् इति ते विहितं तात यथेदम् अनुपृच्छसि नान्यभगवतः किञ्चिद् भाव्यं सदसदात्मकम् न भारती मेऽङ्गमृषोपलक्ष्यते न वै क्वचिन्मे मनसो मृषागतिः न मे हृषिकाणि पतन्ति सत्पथे यन्मे हृदौत्कण्ठैवताधृतो हरिः सोऽहं समाम्नायमयस्तपोमयः प्रजापतीनां वन्दितः पतिः आस्थाय योगं निपुणं समाहित स्तं नाधिगच्छं यत् आत्मसम्भवः नतोऽस्म्यहं तच्चरणं समीयुषां भवच्छिदं स्वस्त्यैनं सुमङ्गलं यो ह्यात्ममाया विभवम् स्म पर्यगाद यथा नभः स्वान्तमथा परे कुतः नाहं न यूयं यद्रतां गतिं विदुर्न वामदेवः किमुता परेशुराः तन्मायया मोहितबुद्धिस्त्वदं विनिर्मितं चात्मशमं विचक्षुमहे यस्वावतारकर्माणि गायन्ति ह्यस्मदादयः नयं विदन्ति तत्त्वेन तस्मै भगवते नमः स एष आद्यः पुरुषः कल्पे कल्पे सृजत्यजः आत्मात्मन्यात्मनात्मानं संयच्छति च पाति च विशुद्धं केवलं ज्ञानं प्रत्यक्षसम्यगवस्थितं सत्यं पूर्णमनाद्यन्तं निर्गुणं नित्यमद्वयं ऋषे विदन्ति मुनयः प्रशान्तात्मेन्द्रियाशयाः ऋषे विदन्ति मुनयः प्रशान्तात्मेन्द्रियाशयः यदा तदेवाशक्तकैस्तिरोधीयेत विप्लुतम् आद्योऽवतारः पुरुषः परस्य कालः स्वभावः सदसन्मनश्च द्रव्यं विकारो गुणेन्द्रियाणि विराट् स्वराट् स्थाश्नु चरेष्णु भूम्नः
अहं भवो यज्ञ इमे प्रजेशा दक्षादयो ये भवदादयश्च स्वर्लोकपालाः खगलोकपाला नरलोकपालास्तल्लोकपालाः गन्धर्वविद्याधरचारणेशा ये यक्षरक्षोर्गणागणाथाः ये वा ऋषीणां वृषभापितॄणां दैतेन्द्रसिद्धेश्वरदानवेन्द्राः अन्ये च ये प्रेतपिशाचभूत कूष्माण्डयादो मृगपक्षिधीशाः यत्किञ्च लोके भगवन्महस्व दोजः सहस्वद बलवत्क्षमावत् श्रीह्रीविभूत्यात्मवदद्भूतार्णं तत्त्वं परं रूपवदस्वरूपं प्राधान्यतो यानृष आमनन्ति लीलावतारान् पुरुषस्य भूम्नः आपीयतां कर्णकषायशोषा ननु क्रमिष्येता इमान् सुपेशान्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीय स्कन्धे षष्ठो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पयेत्। बोलो श्री सुखदेव जी महाराज की जय, व्यास जी महाराज की जय, अपने गुरु माता पिता की जय, संत समाज की जय, आज के आनंद की जय, सब सत्तन की जय, सब भक्तन की जय, अपने गुरु माता पिता की जय। जय जय श्री सीताराम, जय जय श्री राधे, हर हर महादेव। बोलो वृंदावन बिहारी लाल की जय।